योम गंगे च मने च एव कदा आदि सरस्वती नर्मदा सिंधु गविन्दि गुरु गृद्र गङ्गा प्रवासेत एतानि पुण्य तीर्थानि ए देव स्नान कळ वन्द विष्णुर् विष्णुर् विष्णुर्ध्य पुण्यानि पौषे कृष्णे च पंचम्यां सुहादे सुक्रभासरे ब्रन्दाबाना बिहारीसी राधा चरण वंसजी व नमाहि कुलश्रेष्ठ वैद्यनाथ आत्मरूपिना श्री गणेश आत्मजोजिष्ठ भरतात्मजभा भवानी गौता पुत्रवंसस्य कैलासलोचनात्मक दुर्गा प्रसादमासद कानाकेश्वर रूपय ज्योतिर्मयी हि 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 सदुर्गेश जिन्म ईस देवता ब्रूस्व धजामिता पित्या वीरूपाख्य प्रियारूमा शान्ति प्रिय मनस्ताम पूर्तैच स्वमानश करीशे हमरी शेख कनकेश्य बुद्धिशयो गोरखनथ धीरेणु ओङ्कारस्वरजनात्मकं प्रीत्या नीडामतेर्भवं प्रेमा अथर्वकुसुमता अरुणुवन् अरुणेन किशोरेण सतीशेन च सज्जनः गजाननेन शिवस्य माता नीता च ममता ष्ट्रे तथा कोला गोरग्रामस्य जनत मा पश्चादनुसृत्य चिररुणीकृत च मा वासुदेवकृपास्थित्य मुखेश धनजीवनं कामीयं मङ्गलं तिशं यानि नामानि वचसा

भरत वंशला सर्वे सुनात्म प्रिय कारका जगन्नाथ खुशि के पूर जनिकांतनया सर्वे मातृपुरात्मस्तु वैकुंठ वसती जय श्री कर कैलाश जोपि सन्तु श्री बालाजी च राम श्रीकृष्ण सत्तम श्री गायत्री चंगाजी श्री दुर्ग श्रीवाणी जानकी राधा नी सदना ध्रुवात भगवती योन प्रवेश ममच मीम प्रसूता सञ्जीवयत्य किल साधरस्वधा हस्तचरणश्रावणत्वगादी प्राणान् मा भगवते पुरुषाय तुभ्यम् एकत्वमेव बलवन् इदमात्मसख्या मायाख्ययोगो न

सेते पुमानस्वृगनन्तसखस्तदङ्के जन्नाभिसिन्धुरुह काञ्चन लोकपद्म का गर्भेद्युमान् भगवते प्रणतु त्वं नीचमुक्तपरिशुदपि आत्मा कूटस्त आदिपुरुषो भगवास्त्रिधीश

नरकारदेह परेशं परानन्दरूपं वरेणं हरिं रमणी शं भजे भारनाशं प्रपन्ना कीलानन्ददोहप्रपन्नं प्रपन्नात्यशाभिधानं तपो योगयोगीशभावाविभाव्यम् व्यपिशादिनेत्रं बहनेत्रं सरभोगभाजं सुदुरे विभन्तं सदायोगभाया मधुरै विभन्तं चिदानन्दकन्दं सदा राघवेशं विदेहात्मजानन्दरूपं प्रपति मम योगमाया विशेषान् लीला नरकारवृत्तिः सदानन्दलीला कथपूर्णकर्णा रूपा भवतीय लोके अहं मानपानाभिमत्ता प्रमत् न वेदखीलेशामानाभिमान् इदानीं धात्वा

ॐ अथ चैतरि उपनिषत् प्रथमावलि प्रथम प्रथमनुवा ॐ शं नो मित्रः सं वारुणः शं न इन्द्रबृहस्पतिष्णुरुरुक्रम नमो ब्रह्मणे नमस्ते वय त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मवादिशामि ूतं बदिशामि सत्यं बदिशामि तन्मावतु तद्भक्तारमवतु अवतु मां अवतु भक्तार पुंसन्ति सन्ति सन्ति हरि ओम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति बृह

रामलीव हरिणीलमही भाति कामा प्रदा भगवतो माला कल्याणमा भवतु मेघमालयाय कालाम्बुदाे धाराधनेश्वर जातमेव मातुः समस्तजगतान्महनीयमो गुरुभागायत्वर्गवनन्दनाय प्राप्तं पदं प्रवमतः किल यत्प्रभाव माङ्गल्यभागिमधुभागिभिमन्मथेन मर्यालयमन्तरमेकरालय विन्यकाय

घर नम नम भीमशंक नम नोल कृष्णेश्वराय नम नम लघुनाथाय नम नोश्वराय नम नोड़ ब्रह्म नम नोड़ ईश्वर नम नो बंधेश्वर नमशोर नम नम विषुपालय नम नम सब विश्व नमो नम हर महत ओम नमो भगवते वासुदेवाय वागद शरणं नमो नमः ओम शरणं नमो नारायण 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 ओम श्री कृष्ण गुरुदेव नमः गुरुदेव के भजन नमः गुरुदेव के भजन नमः महा ओम भूत भासा जसनि त्वय भरगो देवत्व दीने जीव जोम बट हो जाए

जय मस नम शो नम ओम सरविस्ना पुण्य हरिओं महत्व